ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः। श्री भगवान उवाच, परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं, यज्ञात्वा मुनयः सर्वे परां सिद्धिमिदो गताः, इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः, सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च, मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं, सम्भवः सर्वभूतानां ततो भवति भारत, सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः, तासां ब्रह्म महद्योनिरहं बीजः प्रदः पिता, सत्त्वं रजस्तमैति गुणाः प्रकृतिसम्भवाः, निबध्नन्ति महाबाहो देहे देहिनमव्ययं, तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं, सुखसङ्गेन बध्नाति ज्ञानसङ्घेन चानघ, रजोरागात्मकं विद्धि तृष्णात् सङ्गसमुद्भवं, तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्, तमस्त्वज्ञानजं विद्धि मोहनौ सर्वदेहिनां, प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत, सत्त्वं सुखे संयजयति रजः कर्मणि भारत, ज्ञानमावृत्य तु तमः प्रमादे संयजयत्युत, रजस्तमश्चाभिभूय सत्त्वं भवति भारत, रजस्सत्त्वं तमश्चैव तमस्सत्त्वं रजस्तथा, सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते, ज्ञानं यदा तदा विद्या विवृद्धौ सत्त्वमित्युत, लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा, रजस्येतानि जायन्ते विवृद्धे भरतर्षभ, अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च, तमस्येतानि जायन्ते विवृद्धे कुरुनन्दन, यदा सत्त्वे प्रवृद्धे तु प्रलयं यान्ति देहभृत्, तदोत्तमविदाल्लोकानमलान् प्रतिपद्यते, रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते, तथा प्रलीनस्तमसि मूढयोनिषु जायते, कर्मणः सुकृतस्याहु सात्विकं निर्मलं फलं, रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं, सत्त्वात् संजायते ज्ञानौ रजसो लोभ एव च, प्रमादमोहौ तमसौ भवतो ज्ञानमेव च, ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः, जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः, नान्यं गुणेभ्य कर्तारं यदा द्रष्टानुपश्यति, गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति, गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान्, जन्ममृत्युजरादुःखैर्विमुक्तो मृतमश्नुते। अर्जुन उवाच, कैर्लिङ्गैस्त्रीन् गुणानेतानतीतो भवति प्रभो, किमाचारः कथञ्चैतान् स्त्रीङ्गुणानतिवर्तते। श्रीभगवानुवाच, प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव, न द्वेष्टिसं प्रवृत्तानि न निवृत्तानि काङ्क्षति, उदासीनमदासीनो गुणैर्यो न विचाल्यते, गुणावर्तन्त इत्येव यो वत्तिष्ठति नेङ्गते, समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः, तुल्यप्रिया प्रियोधीरस्तुल्यनिन्दात्मसंस्तुतिः, मानापमानयोस्तुल्योस्तुल्यो मित्रारिपक्षयोः, सर्वारम्भपरित्यागी गुणातीतस्य उच्यते, मैचयौ व्यभिचारेण भक्तियोगेन सेवते, सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते, ब्रह्मणो हि प्रतिष्ठाहमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। श्रीकृष्णार्पणमस्तु।